लोके तावत् तत्त्ववान् ककारः इत्येव कृतिः वर्तते साक्षात् तत्त्वं तावत् ककार एव वर्तते इति कृतिः वर्तते भवद्भिः तत्र विद्यमानमर्थः उच्यते आरोप्यते चेत् सोऽयं ककारः इत्यत्र अभेदकृतिः यज्ञं चेत् प्राणानां भवत्येव स एव अयं ककारः इति तत्र भवद्भिः सः ब्रह्मरूपः प्राणायां ब्रह्मरूपं परन्तु जातिसमानः एव अभेदः इति क्रियते तद्वदेव अस्माभिः ककारः तत्त्ववान् ककारः इत्यत्र आरोपणेन भवति साक्षात् सम्बन्धेन अस्ति चेत् या कृतिः सा ब्रह्मरूपा इति उच्यते ननु अत्र न्यायरक्षानुसारैः गकार औप विसर्गाणामेव वाचकत्वमस्तु तेषामेव लोके प्रतीतेः लोके तावत् स्फोटः अनुभूतः किमर्थं तस्य वाचकत्वम् अङ्गीक्रियते वर्णेष्वेव वाचकत्वम् अङ्गीक्रियतां चेत् वर्णः अनतिरिक्तः एव स्फोटः इति उच्यते अतः लोके स्फोटोऽपि प्रतीयते एव इति अपूर्वकल्पना नास्ति उच्यते सर्वसत्त्वेन अथवा सर्वेषां भवति भूस्तरत्वेन भवति तद्वत् भूस्तरं पर्यायः शक्ति तथा अत्र क्रियकाचरणम् उच्यते वर्णानां वाचकत्वम् अनुपन्नम् यदि प्रत्येकं वर्णः वाचकः इति वा तत्तावत् गकारोत्तर औकारोत्तर विसर्गरूपवर्णानामेव लोके प्रतीत्या तेषामेव वाचकत्वमस्तु अनुभूतस्फोटस्य वाचकत्वं मास्तु इति उच्यते अस्माभिः उच्यते वर्णः अनतिरिक्तत्वास्फोटस्य तेषामेव अनुभूतत्वमेव
एताचार्यैः वर्णानां वाचकत्वं क्रियते तैः इदं विद्यते वर्णानां प्रत्येकं वाचकत्वम् अस्ति बहुत्र वर्णसमूहानां वाचकत्वं वर्तते वा इति அப்போ 2 நாள் யாரோ வச்சிருப்பேக்கா. அடுத்த நாள் வந்து ஸ்ரீகாரியத்தை பார்க்க சொல்றா.
இப்போ இந்த மாதிரி அப்பா சொல்லியிருக்கா சுவாமி.